शब्दरत्नस्य यत्र त्यक्तं तत् आदावेव पठामः किञ्चित्। इति सूत्रमस्तु इति लिङ्गम् आश्रित्य, इति सूत्रं नाम हल्ङ्यापः सोः इति सूत्रमस्तु इति लिङ्गम् आश्रित्य शब्दरत्नकृता किम् उक्तं, तथा न्यासः क्रियते चेत् हल्पदमपि तत्र निविश्यते चेत् तदानीं सुपिः इत्यादि सिद्धिः इति। सुपिस् ततः परं सुप्रत्यये कृते यदि हल्पदं नास्ति तर्हि किं वक्तव्यं, संयोगान्त संयोगान्तलोपेन एव कर्तव्यं, परन्तु ततः पूर्वं सुलोपा सुपिस् इत्यवस्थायां स्को संयोगाद्यरन्ते चैतन्येन संयोगान्तलोपं बाधित्वा तेन संयोगादेः लोपः प्राप्यते। एवं यदि लोपः क्रियेत तदानीं तु धातु संबंधी तद् प्रकृति संबंधी सकारः नास्ति इति कृत्वा पूर्वपधायिको दीर्घ इत्यनेन इकः दीर्घः न स्यात्, सुपीः इति न स्यात्, अपि तु सुपिः इति ह्रस्व इकारयुक्तः युक्तं पदं स्यात्। तस्मात् हल् ग्रहणं कर्तव्यं। हल् ग्रहणे कृते तु सोः एव लोपः भवति, प्रत्ययभूतस्य सकारस्य एव लोपो भवति इति कृत्वा प्रकृतिभूतस्य सकारस्य ऋत्वे इदानीं रेफात् पूर्वस्याः उपधायाः दीर्घे कृते सुपिः इति रूपं साधयितुं शक्यते। कस्मिन् पक्षे? हल् ग्रहण पक्षे। अतः हल्ङ्यापः सो इति सूत्रं भवतु इति। अतएव सुपिः इत्यादि सिद्धि। अन्यथा पदान्ते संयोगादिलोपस्य संयोगान्तलोप अपवादत्वात् आदौ स्को संयोगाद्यन्ते चेति प्राप्तो तत्प्रवृत्तो रवोः इति दीर्घो न स्यात्। इदानीं नास्ति स्को संयोगाद्यन्ते चेति सूत्रं न प्रवर्तते, तदर्थं भिन्नः उपायः एतैः कल्प्यते। किं नाम, तिप्यनस्तेः अनन्तरं सिपि धातुरुर्वा इत्यादि सूत्रं किं विदधाति, धातु संबंधी यः सकारः तस्यैव दत्वं ऋत्वं सम्पादयति। अनेन सूत्रेण आभ्यां सूत्राभ्यां विधीयते। इदानीं यदि सर्वत्रापि एवं सकारान्त पदात् परस्य सोपरे यदि स्को संयोगाद्यरन्ते चैतन्येन सलोपः स्यात् तर्हि ताभ्यां सूत्राभ्यां विधीयमान दत्वऋत्वस्य का गतिः स्यात्? तस्मात् ताभ्यां दत्वऋत्वं विधीयते इति कृत्वा स्को संयोगाद्यरन्ते च इति सूत्रम् अत्र एतादृशस्थलेषु न प्रवर्तते। किञ्च स्कोः इत्यत्र ककारस्य स्को संयोगाद्यरन्ते च इति सूत्रे प्रकृति प्रत्ययम् आश्रित्य प्रकृत्य अन्तर्भूतस्य ककारस्य संयोगादित्वं न भवति इति भाष्यकृता उक्तम्। अर्थात प्रकृति प्रत्यय संयोगेन प्रकृत्यन्ते यदि ककारः अस्ति तर्हि तादृश ककारस्य संयोगादित्वं न अनुमन्यते। एवं च तत्साहज एवं भाष्यकृता ककार विषये उक्तत्वात् ककार साहचर्येण सकारेपि तथा नियमः प्रवर्तते। एवं च यत्र प्रकृति प्रत्यय संयोगः तत्र प्रकृत्यन्ते विद्यमानस्य सकारस्य संयोगादित्वं न भवति। यदि न भवति तर्हि सलोपः न भवति, न प्रवर्तते एव। अतः सलोपः न प्रवर्तते एव। तस्मात् हल् ग्रहणं किमर्थम् इति केचन आक्षिपन्ति एव। परन्तु तथा नियमं कल्पयितुं तथा नियमकल्पने लाघवं किमपि नास्ति। यत् एताभ्यां सूत्राभ्यां तत्स्थाने दत्वं ऋत्वं विधीयते इति कृत्वा स्को संयोगादिति न प्रवर्तते इति वा, ककार साहचर्येण तादृश सकारस्य संयोगादित्वं नास्ति इति वा, तथा कल्पने लाघवं किमपि नास्ति इति कृत्वा तदपेक्षया हल् ग्रहणमेव वरम्। अतः हल्ङ्यापोः सोः इत्येव सूत्रम् अस्तु इति उक्तम्। कीदृशस्य?
ककारः सम्भवति वा न वा? हाँ तदेव स्वीकर्तुं न शक्यते इति उक्तम्। तादृशम् उदाहरणम् इदानीं सर्वत्रापि हाँ अत्रापि उदाहरणम् उखास्वस् इति प्रदर्शित मनस् इत्यत्रापि इदानीं किं जायते? मनस् प्लस् सु इत्यवस्थायां प्रकृतो विद्यमानस्य सकारस्य संयोगादित्वं न भवति। संयोगादित्वं न भवति चेत् नो चेत् संयोगादित्वं न भवति इति कृत्वा सलोपः नास्ति। अतः तत्र हल्ङ्यास्य प्रोक्तं हलित्यनेन हलग्रहणापक्षे अन्यथा संयोगान्तलोपः भवति। यतोहि सकारादित्वं तस्य नास्ति इति को संयोगाद्योरन्ति चेत् सूत्रं न प्रवर्तते। यदि न प्रवर्तते तर्हि प्रत्यये विद्यमानस्य सकारस्य लोपः भवति। हलग्रहणपक्षे हल्ङ्याभ्यसूत्रेण भवतु, अन्यथा यदि इदानीं हलग्रहणं नास्ति संयोगान्तलोपः इति सूत्रेण भवतु, तदानीं मनः इति रूपं साधयितुं शक्यते। तादृशम् उदाहरणं तु दृश्यते। उखास्वस् इत्यत्रापि सैव स्थितिः। अस्तु तर्हि एवं दत्वरुत्वविधानात् ककारसाहचर्यात् कोस् संयोगादिलोप इति न प्रवर्तते इति तु इति कथने लाघवं किमपि नास्ति इति तथा न कथा वक्तव्यं। तदपेक्षया हलग्रहणस्यैव लाघवम् अस्ति इति कृत्वा हलग्रहणमेव भवतु इति। किञ्च नङि सम्मुध्योः इति सप्तम्येव युक्ता। ङि सम्मुध्योः इत्यत्र पूर्वादारभ्य इदानीं चर्चा भवति। अत्र सप्तमी भवति वा षष्ठी भवति इति। षष्ठी पक्षः एतावता अङ्गीकृतः। किमर्थम् अङ्गीकृतः? यदि सप्तमी अङ्गीक्रियते चेत् ङि परे सम्बुद्धि परे इति अर्थः कल्पनीयः। तदानीं तु ङि इत्यस्य यदा सुपांसुलुक् इत्यनेन लुका लुप्यते तदानीं तद् आनेतुं न शक्यते। अतः षष्ट्यन्तपक्षः एव ज्यायान्। षष्ट्यन्तपक्षस्वीकारे ञन्तस्य नकारस्य ञन्तस्य नकारस्य सम्बुद्ध्यन्तस्य नकारस्य न लोपो न भवति इति अर्थं कल्पयामः इति षष्ट्यन्तपक्षः अङ्गीकृतः। वस्तुतस्तु किञ्च नङि सम्मुध्यो इति सप्तमी एव युक्ता। किमर्थं युक्ता इति वदति, तस्य कारणं वदति। ङिग्रहणाच्च न लुमता इत्यस्य एतद्विषये अनित्यत्वम्। सप्तमी पक्षमेव अङ्गीकुर्मश्चेत् ङिग्रहणस्य व्यर्थत्वं प्रतिपादयितुं शक्यते। कथम्? इदानीं सप्तमी पक्षे स्वीकार्य अर्थः कथं स्यात्? ङि परे सम्बुद्धि परे न लोपः न भवति इति। एवं च यत्र ङि इत्यस्य लुक् जातः प्रत्ययलक्षणेन आनेतुं न शक्यते। यदि न शक्यते न शक्यते तर्हि सूत्रे ङि ग्रहणं किमर्थम्? यदि सप्तमी पक्षः स्वीक्रियते तर्हि ङेः यत्र लुक् भवति, ङेः लुकि तस्य प्रत्ययलक्षणेन आनयन असम्भवात् तत्र न लभ्यते एव। ङि परकत्वं कुत्रापि न लभ्यते। यदि न लभ्यते चेत् सूत्रे ङि ग्रहणं व्यर्थं सत् किं ज्ञापयति? नलुमताङ्गस्य इति सूत्रम् अनित्यम्। नलुमताङ्गस्य इति सूत्रम् अनित्यम्। अनित्यम् इति कथनेन इदानीं फलं तस्य चारितार्थं वक्तव्यं। किं फलं स्यात्? यस्मिन् पक्षे नलुमताङ्गस्य इति सूत्रं प्रवर्तते, नलुमताङ्गस्य इति सूत्रं प्रवर्तते, अर्थात् प्रत्ययलक्षणं न भवति, तस्मिन् पक्षे किं भवति? प्रत्ययलक्षणं न भवति चेत् न लोपः भवति। यतोहि ङि न लभ्यते तदानीं। यदि प्रत्ययलक्षणं भवति तदानीं ङि लभ्यते चेत् तदानीं न लोपो न भवति। एवञ्च सप्तमी पक्षः अङ्गीक्रियते चेत् ङि ग्रहणस्य व्यर्थत्वं परिकल्प्य तेन तावत् नलुमताङ्गस्य इत्यस्य अनित्यत्वं कल्पयितुं शक्यते। अवगतम्? सप्तमी पक्षः अङ्गीक्रियते, षष्ठीपक्षे तु अवकाशः एव नास्ति, स्वतः एव अर्थः आयाति।
सप्तमी पक्षम् अङ्गीकुर्मश्चेत् सप्तमी पक्षे ङीपरकत्वं सम्बुद्धिपरकत्वम् अपेक्षते। ङीपरकत्वं सम्बुद्धिपरकत्वम् अपेक्षते, तदानीमेव न लोपो न भवति इति वक्तुं शक्यते। इदानीं ङी इत्यस्य यदा लुक् कृतः तदानीं प्रत्ययलक्षणं न भवति, लुकालुप्तत्वलक्षणं नलुमताङ्गस्य इति निषेधनं न भवति इति कृत्वा ङीपरकत्वं क्वापि न लभ्यते। न लभ्यते इति कृत्वा तर्हि सूत्रे ङीग्रहणं व्यर्थम्। व्यर्थं सत् किं ज्ञापयति? नलुमताङ्गस्य इति सूत्रम् अनित्यम्, अतः सर्वत्र न निषेधयति, सर्वत्र न निषेधे, पक्षे निषेधयति क्वचित् न निषेधयति अपि। अतः यस्मिन् पक्षे प्रत्ययलक्षणं निषेधति इदं सूत्रं, प्रत्ययलक्षणं निषेधति, तदानीं ङी नागच्छति। यदि ङी नागच्छति न लोपो भवति। यस्मिन् पक्षे ङी आगच्छति, ङीपरकत्वं लभ्यते इति कृत्वा न लोपो न भवति। एवं च सुपथिन् सुपथि, हे ब्रह्मन् हे ब्रह्म इति रूपद्वयं साधनार्थम् एकं वार्तिकम् अस्माभिः आश्रितं। किं वार्तिकं? सम्बुद्धौ वा नपुंसकानाम् इति। तद् वार्तिकमेव न कर्तव्यं भवति सप्तमी पक्षम् अङ्गीकुर्मश्चेत्। अवगम्यते? नावगतम्? पुनः वदामि। कस्य ज्ञापकम्? तदेव अनित्यत्वं ङीग्रहण नङि सम्बुद्ध्यो इत्यत्र ङीग्रहणेन ज्ञाप्यते। ङीग्रहणस्य प्रयोजनम् इदानीं सप्तमी पक्षम् अङ्गीकुर्मश्चेत् आदौ सप्तमी पक्षः अङ्गीक्रियते चेत् अर्थः कथं स्यात्? ङी परे सम्बुद्धि परे न लोपो न भवति इति। यदि इदानीं गेः लुक् जातः, लुक् जायते चेत् तस्य प्रत्ययलक्षणेन आनेतुं न शक्यते नलुमताङ्गस्य इति जागृतत्वात्। तर्हि ङीग्रहणं किमर्थं? व्यर्थम्। व्यर्थं सत् किं ज्ञापयति? नलुमताङ्गस्य इति सूत्रम् अनित्यम्, अर्थात् सर्वत्र न प्रवर्तते। अतः यत्र प्रवर्तते तदानीं सम्बुद्धिः नागच्छति, सम्बुद्धिः नागच्छति न लोपः भवति। न लोपः भवति। यत्र प्रत्ययलक्षणेन अस्य अनित्यत्वम् अङ्गीक्रियते, कस्य अनित्यत्वं? नलुमताङ्गस्य, तदानीं प्रत्ययलक्षणं भवति। प्रत्ययलक्षणं यदा भवति तदानीं ङीपरकत्वं लभ्यते। यदि ङीपरकत्वं लभ्यते तदानीं न लोपो न भवति नङि सम्बुद्ध्यो इत्यनेन इति वक्तुं शक्यते। एवं च रूपद्वयम् अनेन नलुमताङ्गस्य इत्यस्य अनित्यत्व आश्रयणेन रूपद्वयं कर्तुं शक्यते। रूपद्वयं कर्तुं कः प्रयत्नः अस्माभिः कृतः आसीत्? वार्तिकं कृतमासीत्। यत् नपुंसकलिङ्गे, विशेषतः नपुंसकलिङ्गे न लोपः विकल्पेन भवति, सम्बुद्धौ वा नपुंसकानाम् इति। तद्वार्तिकं कस्मिन् पक्षे अङ्गीकृतं? षष्ट्यन्तपक्षम् आश्रित्य तादृशं वार्तिकम् अपेक्षते इति उक्तवान्। इदानीं सप्तमी पक्षे सूत्रस्य अनित्यत्वेनैव, नलुमताङ्गस्य इति सूत्रस्य अनित्यत्वेनैव रूपद्वयं सिद्ध्यति इत्यतः इदानीं तस्य वार्तिकस्यापि अपेक्षा न भवति इति सप्तमी पक्षः एव ज्यायान् वस्तुतः। तेन अपूर्ववचनं किमपि न वक्तव्यं भवति। रूपद्वय साधनार्थं यत् अपूर्ववचनं षष्ट्यन्तपक्षं स्वीकुर्मश्चेत् तादृशं वचनं वार्तिकम् आरम्भणीयं भवति। इदानीं सप्तम्यन्तपक्षम् अङ्गीकुर्मश्चेत् सूत्रस्य अनित्यत्वेनैव रूपद्वयं सिद्ध्यति इति कृत्वा पुनः तादृशम् अपूर्ववचनं किमपि वक्तव्यं न भवति इति लाघवं खलु। अस्मिन् स्थले ङीपरकत्वं लाभः तस्य अनित्यत्व ज्ञापनेन भवति। ङीपरकत्वलाभः तस्य अनित्यत्व ज्ञापन पुरस्सरं भवति। नलुमताङ्गस्य इति विकल्पेन प्रवर्तते इत्यत्र अयमेव गमकम् एतदेव ज्ञापकम्। एवञ्च ङीग्रहणात् नलुमत इत्यस्य एतद् विषये अतः उक्तम् एतद् विषये अनित्यत्वम् इति। अतः एतद् उक्तम्। अस्मिन् विषये इत्युक्ते सप्तमी पक्षे एव तथा
विकल्पेन नलुमताङ्गस्य प्रवर्तते विकल्पेन न प्रवर्तते। निग्रहणाच्च नलुमता इत्यस्य एतद् विषये अनित्यत्वम् एतन्मूलकमेव वानपुंसकानाम् इति वार्तिकम्। अतः वानपुंसकानां वार्तिकम् एतन्मूलकमेव, अर्थात् नलुमताङ्गस्य इति अनित्येन यत् प्रतिपाद्यते, किं प्रतिपाद्यते, रूपद्वयं प्रतिपाद्यते, तदेव तद्वार्तिकमपि वदति। अतः अस्य अनुवादकमेव नलुमताङ्गस्य इति अनित्यज्ञापनेन यत् साधितं, किं साधितं, रूपद्वयं साधितं, तस्य एतत् वानपुंसका सम्बुद्धौ वानपुंसकानाम् इति तत् अनुवादकमेव, अपूर्ववचनं न भवति। षष्ट्यन्तपक्षे तु अपूर्ववचनमेव वक्तव्यं भवति। विकल्पेन न लोप निषेधार्थं तदर्थं पृथक्तया तद् वचनमेव वक्तव्यम्। अतः षष्ट्यन्तपक्षे तद्वार्तिकम् अपूर्ववचनं, सप्तम्यन्तपक्षे नलुमताङ्गस्य अनित्यस्य अनुवादकम् इति लाघवं खलु। अतः वस्तुतस्तु सप्तमीपक्षः एव ज्यायान् इति वदति। अवगतम् आचार्यः? यदि एवं क्रियते चेत् तर्हि पुल्लिङ्गे हे राजन् इत्यादोऽपि विकल्पं स्यात्। नपुंसकलिङ्गविषये। अतः सम्बुद्धिग्रहण न ये सम्बुद्धौ इत्यत्र सूत्रं तत्रैव प्रवर्तते हे राजन् इत्यादिषु। कुत्र न प्रवर्तते? हे राजन् तत्र प्रवर्तते, तत्रापि विकल्पं स्यात्। न, तत्र विकल्पः न भवति। तदर्थं सम्बुद्धिग्रहणम् अपेक्षते इति अग्रे वदति। सम्बुद्धिग्रहणम् अपेक्षते। सम्बुद्धिग्रहणस्य प्रयोजनं तत्र नास्ति। सम्बुद्धिग्रहणस्य प्रयोजनं तत्र पूर्वं किम् उक्तं, तत्र सम्बुद्धिग्रहणं किं ज्ञापयति इति उक्तं, संयोगान्तलोप नासिद्धः इति ज्ञापयति इति उक्तं। ननु सम्बुद्धिग्रहणं सुतरां व्यर्थं नास्ति खलु, नपुंसकादिषु तस्य चारितार्थ्यमस्ति इति खलु इति उक्तं खलु। तदानीं चारितार्थ्यप्रदर्शनावसरे इदानीं सम्बुद्धिग्रहणस्य यत् प्रयोजनं तत्र हे ब्रह्मन् इत्यादिषु तदपि प्रदर्शयितुं न शक्यते इति तत्र उक्तम्। इदानीं तदेव उपपादयतु। इदानीं पुनः अग्रे वदति इदानीं ङीग्रहणप्रयोजनम् उक्तं। ङीग्रहणप्रयोजनं किम् उक्तं? ङीग्रहणेन तस्य सप्तमीपक्षे अङ्गीकारे ङीग्रहणस्य व्यर्थत्वं परिकल्प्य व्यर्थत्वात् नलुमताङ्गस्य इत्यस्य अनित्यत्वं ज्ञाप्यते। इदानीम् अग्रे सम्बुद्धिग्रहणस्यापि प्रयोजनम्। अतः सम्बुद्धिग्रहणं व्यर्थं सत् खलु तथा ज्ञापयेत्। किं ज्ञापयेत्? संयोगान्तलोपः नासिद्धः इति। इदानीं सम्बुद्धिग्रहणस्य प्रयोजनम्। इदानीं भवतां प्रश्नः कः आसीत्? प्रश्नः एवम् अस्ति, न हि सम्बुद्ध्योः इति तत्र अनित्यत्वम् अस्ति अस्य सूत्रस्य। तस्य सूत्रस्य अनित्यत्वं नास्ति खलु, नलुमताङ्गस्य इत्यस्य अनित्यत्वम् अस्ति। नलुमताङ्गस्य इत्यस्य अनित्यत्वं, न सम्बुद्धेः इत्यस्य अनित्यत्वं नास्ति। अतः हे राजन् इत्यत्र नलुमताङ्गस्य इत्यस्य अनित्यत्वं ज्ञापन आश्रयेण ब्रह्मन् इत्यादौ नकारस्य लोपः विकल्पेन भवति। सम्बुद्धिम् आश्रित्य नङि सम्बुद्ध्यो इति विकल्पेन प्रवर्तते। तथैव राजन् इत्यादौ अपि नकारस्य लोपः विकल्पेन स्यात् इति तस्य देशः। न सः तु अन्यथा विचिन्त्य तथा उक्तम्। किमिति? रूपद्वयं स्यात् तत्रापि, यथा अत्र हे ब्रह्म इत्यादि। इत्यत्र यथा रूपद्वयम् अत्रापि स्यात्। परन्तु एतद् ज्ञापकम् इदानीं नपुंसकलिङ्गानां कृते खलु, अतः अस्य अनुवादकम् इति वदति। तथा कथं वक्तुं न शक्यते, असम्बुद्धौ इति साक्षात्। तत्तु अगतिककृतित्वात् तथा वक्तव्यम्। एवं तर्हि यदि एवं ज्ञाप्यते चेत् नङि सम्बुद्धो इत्युक्ते नलुमताङ्गस्य अनित्यत्व ज्ञाप्यते चेत् एवं तर्हि नङि सम्बुद्धौ इत्यस्यापि विकल्पेन प्रवृत्तिः स्यात् खलु। तस्य विकल्पे अनित्यत्वं चेत् अस्यापि विकल्पेन प्रवृत्तिः स्यात् नङि सम्बुद्धौ इत्यस्य।
एवञ्च हे राजन् इत्यादिष्वपि पक्षे राजा न लोप निषेधयितुं न शक्यते। हाँ एवं सत्यं लुक् नास्ति खलु। हाँ नलुमताङ्गस्य निषेधः सत्यं तदेव। नलुमताङ्गस्य इति अनित्यत्वाश्रयेण आश्रयणं कुत्र यत्र लुकालुप्तं भवति। अत्र हे राजन् इत्यादि तु लुकालुप्तं नास्ति खलु, लुकालुप्तं नास्ति खलु, अतः तत्तन्तु नित्यं तत्र प्रवर्तते। सत्यं तथैव। कः कोऽपि पठति वा अग्रे? अहमेव पठामि वा? यदि सप्तमी पक्षे स्वीक्रियते चेत् हाँ लोपात् प्राक् सुलोपः भवति। किमन्ते? न लोपात् प्राक् सुलोपः भवति, अस्य ज्ञापनं कथं भविष्यति? न लोपात् प्राक् सुलोपस्य ज्ञापकं करोति नङि सम्बुद्ध्यो अत्र सम्बुद्धिग्रहणेन ज्ञायते तद् न भवति, तदग्रे प्रत्याख्यायते। सम्बुद्धिग्रहणस्य चारितार्थमस्ति, अतः तादृशं ज्ञापयितुं न शक्यते इति वदति। सम्बुद्धिग्रहणस्य चारितार्थमस्ति इति वदति। अस्तु अग्रे कोऽपि पठति वा? एतन्मूलकमेव वानपुंसकानाम् इति वार्तिकम्। एवं च ब्रह्मण्याद्यर्थसम्बुद्धिग्रहणस्य आवश्यकत्वेन ज्ञापकासंभवः। एवं च ब्रह्मन् अद्यर्थं ब्रह्मन् इत्यादिषु रूपद्वय साधनार्थं सम्बुद्धिग्रहणम् आवश्यकं। सम्बुद्धिग्रहणम् आवश्यकं। सम्बुद्धिग्रहणं व्यर्थं सत् खलु तादृशं ज्ञापयेत्। किं ज्ञापयेत्? संयोगान्तलो द्वयमपि ज्ञापनद्वयमपि किं किं सम्बुद्धिग्रहणेन किं किं ज्ञापितमासीत् इति सुलोपो। इदानीं सम्बुद्धिग्रहणस्य प्रयोजनं ब्रह्मन् इत्यादिषु वैकल्पिकार्थम् आगतमिति कृत्वा तद् व्यर्थं नास्ति इति कृत्वा तादृशं ज्ञापक असम्भवः। तादृशं यद् ज्ञापनं भवद्भिः दत्तं तद् असम्भवः एव। तद् व्यर्थीभूय ज्ञापयेत्, परन्तु अत्र व्यर्थता नास्ति। अपूर्वना करणेन सिद्धप्रत्याख्यानं तु न युक्तम्। इदमेवाभिप्रेत्य सूत्रशेषे भाष्ये तस्मादशक्यो हल् प्रक्तलोपः संयोगान्तलोपो विज्ञातुम्। एवं च ब्रह्मणाद्यर्थं सम्बुद्धिग्रहणस्य आवश्यकत्वेन ज्ञापक असम्भवः। ब्रह्मन् इत्यादिषु वैकल्पिकार्थं सम्बुद्धिग्रहणम् अपेक्षते, तस्मात् तेन ज्ञापयितुं न शक्यते इति उक्त्वा अपूर्ववचनकरणेन सिद्धप्रत्याख्यानं तु न युक्तम्। अपूर्ववचनं किम् उक्तं भवद्भिः? वार्तिकं सम्बुद्धौ वानपुंसकानाम् इति अपूर्ववचनम् आश्रित्य यत् सिद्धमस्ति, किं सिद्धमस्ति? सम्बुद्धौ ग्रहणं सिद्धमस्ति। तादृशप्रत्याख्यानं तु न समीचीनं। यत् सिद्धमस्ति अपेक्षते, कुत्र अपेक्षते? ब्रह्मन् इत्यादिषु वैकल्पिकार्थं। तादृश आवश्यक यत् सिद्धं वस्तु अपूर्ववचनेन खण्डयितुं न शक्यते। अपूर्ववचनं यद् भवद्भिः उच्यते किम्? असम्बुद्धौ वानपुंसकानाम् इति। तादृशवचनेन सिद्धस्य वस्तुनः बाधः अथवा सिद्धस्य वस्तुनः खण्डनं कर्तुं न शक्यते। अतः सम्बुद्धिग्रहणं ब्रह्मन् इत्यादिषु रूपवैकल्पिकार्थम् अपेक्षते। तेन पृथक् तद्वार्तिकं न कर्तव्यं भवति इति लाघवमेव। अपूर्ववचनकरणेन सिद्धप्रत्याख्यानं तु न युक्तम्। तेन वचनेन, केन वचनेन? असम्बुद्धौ वानपुंसकानाम् इति वचनेन असम्बुद्धौ ग्रहणम् इति यद् व्यर्थम् उच्यते तत् तादृशं युक्तं न भवति। इदमेव अभिप्रेत्य सूत्रशेषे भाष्ये तस्मात् अशक्यो हलपृक्तलोपः संयोगान्तलोपो विज्ञातुम्। एतत् सर्वम् आकलय्य भाष्यकृता किमुक्तं? यत् हलपृक्तलोपः संयोगान्तलोपो विज्ञातुम्। यत्र
राजा इत्यादिषु यत्र अपृक्तहलः लोपः प्राप्त इत्युक्ते इदानीं हलग्रहणम् आवश्यकम् इति आगतम्। हलग्रहणम् आवश्यकम् एवञ्च यत्र हल्याभ्येति सूत्रेण अपृक्तहलः लोपः प्राप्यते तादृशस्थले संयोगादिलोपेन कार्यं कर्तुं न शक्यते इति भाष्यकृता उक्तम्। अनेन किम् आगतं हलग्रहणं भाष्यकाराणामपि अभीष्टमेव। अवगतम्? अपूर्ववचनं तदेव वार्तिकं खलु। तत् वार्तिकम् आश्रित्य असम्बुद्धौ इति ग्रहणं व्यर्थमिति कल्पितं खलु भवद्भिः। तत् वार्तिकम् आश्रित्य सा कल्पना कृता खलु। किम् इति उक्तं खलु। तादृशं खण्डे तत्तु अपूर्ववचनं नास्ति खलु। तद् अपूर्ववचनं सप्तमी ग्रहणपक्षे इदानीम् अपूर्वं नास्ति खलु। सप्तमी ग्रहणपक्षे सप्तमी विभक्त्या एव वैकल्पिकत्वं साध्यते। तर्हि तद्वचनम् अपूर्ववचनं नास्ति खलु। अतः तद् अपूर्ववचनम् आश्रित्य तादृशं खण्डनम् असम्बुद्धि इति ग्रहणस्य यत् प्रयोजनानन्तरं भवद्भिः प्रदर्श्यते तद् प्रदर्शितुं न शक्यते खलु। यतोहि तद् अपूर्ववचनं नास्ति। तद् वार्तिकम् अपूर्ववचनं नास्ति। तस्यैव अनुवादकं कस्य सप्तम्यन्तपक्षस्वीकारे ब्रह्मन् इत्यादौ वैकल्पिकार्थं तद् अपेक्षते। अवगतम्? इदमेव अभिप्रेत्य सूत्रशेषे भाष्ये तस्मात् अशक्यो हलपृक्तलोपः संयोगान्तलोपो विज्ञातुम्। अतः भाष्यकारेण किमुक्तं यत्र अपृक्तहलः लोपः प्रसक्तः तादृशस्थले संयोगान्तलोपं कर्तुं न शक्यते। न शक्यते कस्मिन् पक्षे यदा हल् गृह्णीमः। हल् गृह्णीमश्चेदेव खलु अपृक्तहलः लोपः इति वक्तुं शक्यते। अनेन भाष्येणापि एतदागतं किमागतं भाष्यकाराणां हल्ग्रहणम् अभीष्टमेव। न चेत् विज्ञायेत तद् अग्रे पुनः वदन्ति भाष्यकारः किमिति न चेत् विज्ञायते द्विहलपृक्तग्रहणं तिस्योश्चग्रहणं कर्तव्यम् इति उक्तम्। हलग्रहणस्य अभीष्टतां प्रदर्श्य पुनः किम् उच्यते द्विहल् अपृक्तग्रहणं तिस्योश्चग्रहणं कर्तव्यम्। यद् नापेक्षते इति पूर्वम् उक्त्वा इदानीं पुनः भाष्यकृता किम् उक्तं तिस्योः अपि ग्रहणं कर्तव्यं द्विहल् ग्रहणमपि कर्तव्यम् अपृक्तग्रहणमपि कर्तव्यम् इति एतत् सर्वं ग्रहणं कर्तव्यम् इति उक्तम्। अतः पूर्ववत् सूत्रं पुनः यत् सूत्रम् इदानीं न्यूनी जातमास्ति हल्न्यापः सोहो इति जातमासीत् इदानीं पुनः भाष्यकारेण कृतं एतत् सर्वम् अपेक्षते। यतोहि एतेषां सर्वेषां पदानां प्रयोजनानि सन्ति एव। तदेव तस्मात् अशक्य हलपृक्तसंयोगान्तलोपवेद न चेत् विज्ञायते द्विहलपृक्तग्रहणं तिस्योश्चग्रहणम् इत्युक्तम्। न चेत् नाम तत्र एतेषामपि ग्रहणम् अवश्यं कर्तव्यम् इति। एवं चेत् न चेत् नाम तत्र एवं चेत् यथा हलग्रहणं कर्तव्यं यतोहि यत्र अपृक्तहलः लोपः सम्भवति तत्र संयोगान्तलोपः न कर्तव्यः। एवं चेत् एतेषामपि ग्रहणं कर्तव्यं। केषां ग्रहणम् अन्येषाम् अपृक्त द्विहल् इत्यादीनामपि ग्रहणं कर्तव्यम्। न चेत् इति शब्दस्य पृथक् अर्थः वा कोऽपि एवं चेत् इति अर्थः तस्य साङ्गत्यम् एवं भवति। हल् ग्रहणं तु कर्तव्यम् इति आगतं पूर्वस्मिन् वाक्ये हल् ग्रहणं कर्तव्यम् इति आगतम्। एवञ्च नहीं तो हिंदियां भी एवं उच्यते एवं व्यवहार नहीं तो इनका भी ग्रहण कर लेना चाहिए। हिंदियां एवं व्यवहार निषेधार्थ वचनस्य ऐसे नहीं तो ऐसे भी कर लेना चाहिए। एवं भी उच्यते खलु सामान्य व्यवहारे एवं व्यवहारोपि अस्ति यद नहीं तो ये चलो ये सबको भी ले लो। संस्कृते अपि तादृशः व्यवहारः अस्ति। न चेत् सर्वथा निषेधार्थकः नास्ति तत्र। तादृशः व्यवहारः लोके यथा अस्ति
लोके यथा व्यवहार लोके कथं व्यवहारः शास्त्रे तथा क्वचित् व्यवहार अवश्यं भवत्येव तादृशः व्यवहार अवश्यं भवत्येव लोके यथा व्यवहरामः वयम् अस्माकं कथनशैली सा शैली क्वचित् शास्त्रेषु पूर्वं दृष्टा अतः सा शैली लोके आगता एवं स्वभावतः शैली नागच्छति क्वचित् तस्य मूलं भवत्येव न चेत् विज्ञायते द्विहल अप्रत्यग्रहणं तिस्योश्च ग्रहणं कर्तव्यम् इत्युक्तम् इति सूत्रम् इति उपलक्षणम् अतः इदानीं मनोरमाकारेण किम् उक्तमासीत् हल्ङ्यापः सोः इति तत् केवलम् उपलक्षणं मात्रं समर्थयति किञ्चित् शब्दरत्नकारः समर्थयति किञ्चित् तत् केवलम् उपलक्षणत्वेन तैः तथा उक्तं वस्तुतः एतेषां सर्वेषां पदानामपि ग्रहणं कर्तव्यम् इति उपलक्षणमात्रेण केवलं हल्ङ्यापः सो वस्तुतः तेषां मनः किमिति ते एव जानन्ति परन्तु अयं समर्थयन् तथा वदति तद् उपलक्षणत्वेन तेषां ग्रहणं कृतं वस्तुतः भाष्यकाराणाम् अयमाशयः यत् एतेषामपि ग्रहणं भवतु इति अतः मनोरमाकारेण यद् हल्ङ्यापः सोः इति उक्तं तत् केवलम् उपलक्षणमात्रं तेषामपि आशयः अस्ति एतेषां पदानामपि ग्रहणं सूत्रे भवतु इति किमिति ओहो अस्तु पठतु इति सूत्रमित्युपलक्षणम् अलङ्ज्ञाप्य सूतिसि हलिति सूत्रमस्ति इति आस्यात् सूत्रम् अस्तु इति आशयात् अस्तु इति आस्यात् अतः उपलक्षणमात्रं तथा उक्तं वस्तुतः सूत्रं कीदृशं स्यात् हलङ्यापः नास्ति हल्ङ्यापः सूतिस्यः पदद्वयं नाङ्गीकृतं तदेव उदाहरणं पदद्वयम् एतावता नाङ्गीकृतं किं नाङ्गीकृतम् अपृक्तं दीर्घः तत्पूर्वं मनोरमाकारेणापि प्रत्याख्यातम् उभयपदद्वयम् अतः इदानीमपि तादृशं ते अङ्गीकुर्वन्ति अर्थात् अस्तु भाष्यकाराणां वचनपुरस्सरं सूतीसी इत्यादीनां ग्रहणं भवतु द्विहल् ग्रहणं भवतु परन्तु अपृक्तग्रहण अभावेपि कार्यं भवति दीर्घग्रहण अभावे तत् कथं भवति इति पूर्वं साधितमेव तस्य प्रकारान्तरं क्वापि एतावता न प्रदर्शितं यद् एवमपि भवति अतः तद् ग्रहणम् अपेक्षते तस्य प्रयोजनम् एतावता अन्यथा न प्रतिपादितम् अतः तेषां एतेषां दृष्ट्या मनोरमाकाराणां दृष्ट्या शब्दरत्नकाराणां दृष्ट्या इदानीमपि अपृक्तग्रहणं नापेक्षते दीर्घग्रहणं नापेक्षते इति अतः शब्दरत्न पूर्वं पश्यन्तु भाष्ये एवं ग्रहणम् अपृक्तग्रहणम् इति उक्तं भाष्यकाराणाम् आशयः परन्तु अपृक्तग्रहणस्य अन्यथा प्रयोजनं संसाध्य अपृक्तग्रहणं नापेक्षते इति उक्तं पूर्वम् उक्तमासीत् मनोरमाकारेण उक्तं तस्य समर्थनम् एतैः अपि कृतमासीत् तस्य प्रकारान्तरं किमपि एतावता नोक्तम् अर्थात् एतयोः मनसि इदानीं किमस्ति अपृक्तग्रहणम् अस्मिन् सूत्रे न भवति चेदपि चिन्ता नास्ति दीर्घग्रहणं नास्ति चेदपि चिन्ता नास्ति एवं च इदानीं सूत्रस्वरूपं कथं स्यात् हल्ङ्यापः सूतिसि हल् हल्ङ्यापः सूतिसि हल् इति सूत्रम् अस्तु इति आशयात् अत एव विभाराज्यमित्यादौ ढ्रलोप इति दीर्घसिद्धिरिति अन्यथा प्रतिपादितं खलु अभिनोत्र इत्यत्र हल् ग्रहणं कृतं खलु हल् ग्रहणस्य प्रयोजनं तद् हल् ग्रहणस्यैव प्रयोजनं खलु हल् ग्रहणं कृतं खलु इदानीं किमर्थं न भवति अत एव का पठति अत एव विभाराज्यमित्यादौ ढ्रलोप इति दीर्घसिद्धिरिति अत एव अविभाराज्यम् इत्यादौ ढ्रलोप इति दीर्घसिद्धिरिति अविभाराज्यम् इत्यत्र ढ्रलोप भवति कथं भवति इत्युक्ते अविभर् इति जातम् अविभर् इति जातं ह्यः रूपसाधनं कृतं पुनः एकवारं वदामः अतः स्मर्यते अविभः इति कथं रूपं जायते कोऽपि वदेत् सर्वदा अहमेव वदामि इति नास्ति भवान् वदति न वदति अरे
अहं तु ह्यः वारद्वयं वारचतुष्टयं वा उक्तवान् अविवाह इति रूपं कथं सिद्ध्यति भवान् वदति हा वदतु अविवाह इति कथं भवति डुभ्रिय भरणे धातोः लङ् लकारे मध्यमपुरुषे एकवचने भ्रिय प्रथम पुरुष एकवचने प्रथमपुरुषे एकवचने तिप् प्रत्यय इत्यस्य त इति शेषे हाँ इकारस्य लोपः लङ् लकारः खलु ङित् लकारः इतस्य इकार लोपो भवति पुनः श्लौ इत्यनेन द्वित्वे सति भ्रियामित् इत्यनेन सूत्रेण हाँ कथं द्वितीये सति किं स्थितिः का इति वदतु द्वित्वे अड् आगमिष्यति अ भ्री भ्री त इति दशायां पुनः पूर्व अभ्यास भ्री इत्यस्य स्थाने भ्रियामित् इत्यनेन सूत्रेण इत्वे पुनः अभ्यासे चर्च इत्यनेन चर्त्वे अ बि भ्री विशेष इत्यादिकं कृत्वा पुनः अ बि भ्री त इति दशायां तत्र गुणे सति पुगन्तलघुपदस्य च इत्यनेन गुणे सति अ बि भर त गुणे सति अ बि भर त इति दशायां अबिभर प्लस त इदानीम् अविभर प्लस त इति जातम् इदानीं तकारस्य तर्हि कथं लोपः कर्तव्यः हलग्रहणम् अस्ति इति कृत्वा अनेन सूत्रेण हल्ङ्याभ्यो दीर्घासुदिस्य प्रत्ययं हल् इत्यनेन कर्तव्यम् एवं च तेन भवति चेत् किं भवति एवं च ऋत्वं भवति अविभः इति भवति विसर्गः भवति अविभः इति भवति इदानीम् अविभर प्लस राज्यम् अविभर प्लस राज्यम् यदि हल् ग्रहणं न स्यात् अथवा तीसि ग्रहणं वा न स्यात् चेत् इदानीं हल् ग्रहणाभावे किं स्यात् संयोगान्तस्य लोपः इत्यनेन खलु लोपः वक्तव्यः यदि संयोगान्तस्य लोपः इत्यनेन तकारस्य लोपः क्रियते तदानीम् अग्रे राज्यमस्ति इति कृत्वा रोर् इति सूत्रदृष्ट्या किं स्यात् संयोगान्तलोपः अविभर राज्यम् इदानीं रेफस्य रोर् इत्यनेन लोपो भवति तदनन्तरं ढलोपे पूर्वस्य दीर्घोण इति अणः दीर्घे कृते अविभा राज्यम् इति भवति यदि हल् ग्रहणं नास्ति चेत् तर्हि तकारस्य लोपः अविभर्त इत्यवस्थायां तकारस्य लोपः केन वक्तव्यः संयोगान्तस्य रात्सस्य कथं भवति अनन्तरं तकारः अस्ति प्रश्ले सः पक्षः इदानीं ग्रहणम् अस्ति चेदिति रात्सस्य नियमं करोति रेफात् परस्य तस्य लोपः सपक्षः तर्हि एवं च इदानीं यदा उच्यते तदानीं किं स्यात् ढलोप तर्हि रात्सस्य इति सूत्रं कुत्र अस्ति एकवारं पश्यन्तु रोरि इति सूत्रं रात्सस्य इति सूत्रं कुत्र कथमं सूत्रं रात्सस्य इति सूत्रं रोर् इति सूत्रं पश्यतु तत्तु अग्रे अस्ति तृतीयपादे एवं च अत एव अविभाराज्यम् इत्यादौ ढलोप इति दीर्घसिद्धिरिति तदानीं किं स्यात् रोरि इति सूत्रदृष्ट्या रात्सस्य सिद्धमेव खलु संयोगान्तस्य लोपः इत्येव वक्तव्यं तत्र तद्दृष्ट्या तस्य असिद्धत्वं कथं तत् परं सूत्रमस्ति चतुर्थ तदेव
हाँ किं किं संयोगान्तस्य लोपः कुत्र अस्ति? हाँ एकवारं स्पष्टतया वदन्तु। संयोगान्तलोपः कुत्र अस्ति? हाँ तृतीये पादे। तर्हि हाँ तर्हि कथम् अत्र अत एव अविभाराज्यम् इत्यादौ ढलोपे दीर्घसिद्धिरिति संयोगान्तलोप इति सूत्रं पूर्वमेव अस्ति। रोरि इति सूत्रं परमस्ति। तर्हि रोरि इति दृष्ट्या संयोगान्तलोपः सिद्धः इति वक्तव्यं वा? आदौ रोरि इति कर्तव्यं खलु, तदानीमेव ढलोपे। रोरि भवति चेदेव खलु तदानीं ढल् तदानीमेव खलु तस्य प्रसक्तिः। रोरि न प्रवर्तते इति कृत्वा ढलोपे न स्यात् इति वक्तव्यं। परन्तु इदानीं संयोगान्तलोपः अन्यथा तस्मिन् कर्तव्ये संयोगान्तलोपस्य असिद्धत्वात् दीर्घो न स्यात् एतेन अविभाराज्यमित्यादि दीर्घदृष्ट्या संयोगान्तलोपः सिद्धः इति वक्तव्यम्। एतेन अविभाराज्यमित्यादि मौलान्त्यनिष्कर्षो अयुक्त इति मौलान्त्य नाम परोक्तम् अपास्तम्। एतत्तु सिद्धान्तत्वेन अत्र उच्यते। अतएव एवं सूत्रन्यासस्वीकारे कथं न्यासः? हल्न्यापः सूतिसि हल् इति सूत्रमस्तु इति न्यासस्वीकारे अतएव अभिभाराज्यम् इत्यादौ ढलोपिति दीर्घसिद्धिरिति दीर्घ। किमपि भैरव्यां किमपि उक्तं वा? पश्यतु एकवारम्। हाँ तदेव ममापि तदेव। टी ग्रहणं नास्ति चेत् तदानीम् अनेन लोपं कर्तुं न शक्यते। एवं यदि टीसी ग्रहणं नास्ति तत्पक्षे तद् तथापि संयोगान्तलोपस्य सिद्धत्वं तु अस्ति खलु। असिद्धत्वं कथं? रोरिदृष्ट्या तस्य सिद्धत्वं तु अस्ति खलु। अस्तु हल् ग्रहणस्य वा प्रयोजनं भवतु, टीसी ग्रहणस्य वा प्रयोजनं भवतु, परन्तु संयोगान्तलोपसूत्रं पूर्वमस्ति, रोरि इति सूत्रं परमस्ति। सत्यम् एतत् खलु त्रिपाद्यमस्ति वा? तर्हि संयोगान्तदृष्ट्या रोरि एव असिद्धं स्यात्। रोरिदृष्ट्या संयोगान्तः असिद्धम् इति वक्तुं न शक्यते। मौलान्त्यं निष्कर्ष अयुक्त इति परोक्तम् अपास्तम्। इत्युक्ते मौलान्त्यं सूत्रसङ्ख्या सम्यक् अस्ति खलु। अन्ते उक्तम् एतेन अभिभाराज्यम् इत्यादि असिद्ध्य मौलान्त्यं निष्कर्षः युक्तः। नाम मौलान्त्यं नाम इदानीं मौले अन्ते उक्तम् हल्याभ्यो इत्येव सूत्रमस्तु इति यद् निष्कर्षः उक्तः सः अयुक्त इति परोक्तम् अपास्तम्। सः पक्षः इदानीं वरेण यद् उक्तं तद् अपास्तम्। इदानीं समीचीनं न तत्तु अपास्तम्। इदानीं शब्दरत्नकारस्य इमां पङ्क्तिं कथं सङ्घटयामः? अतएव अविभाराज्यम् इत्यादौ ढलोप इति दीर्घसिद्धिरिति
दीर्घसिद्धिः कथं भवति? तद् भैरवकारः काराशयः हा। वक्तुं शक्यते वा? सः वदति इदम् अन्येन उक्तं सूत्रम् अस्तु इति आशयः। किं हल्ङ्यापः सूतिसि हल् इति वा? दीर्घसिद्धिरस्ति। हा। दीर्घसिद्धिरिति एकवारं पुनः पश्यन्तु संयोगान्तलोपरोधीति मम तत्रैव संशयः। सम्यक् अस्ति। संयोगान्तलोप इति सूत्रं पूर्वमेव अस्ति, रोर् इति सूत्रं परमेव अस्ति। तर्हि रोरि दृष्ट्या संयोगान्तलोपः सिद्धः एव, असिद्धः इति वक्तुं न शक्यते इति वा? भैरवीकारः किं वदति? दीर्घसिद्धिरिति अन्यथा दीर्घसिद्धिरिति अस्तु, अर्थात् डलोपे इत्यनेन दीर्घसिद्धिः भवतु। अन्यथा तस्मिन् कर्तव्ये रोरि इति कर्तव्ये संयोगान्तलोपस्य असिद्धत्वात् कथम् असिद्धत्वं वक्तुं शक्यते? तदेव असिद्धत्वात् दीर्घो न स्यात्। असिद्धत्वं कथं वक्तुं शक्यते? तदेव अग्रे अस्ति दीर्घो न स्यात् एतेन अभिभाराज्यम् इत्यादि असिद्ध्य इति सः चिन्तयति। संयोगादिलोपः असिद्धः इति सः चिन्तयति। तेन अभिभाराज्यमिति असिद्धं भवति इति न सिद्ध्यति। इति असिद्ध्या मौलान्त्यं निष्कर्षः अयुक्तः इति अतः मौल यद् उक्तं सः निष्कर्षः न युक्तः इति कश्चित् वदति, सः इदानीम् अपास्तः। सः इदानीम् अपास्तः शब्दरत्नकारस्य आशयः इत्युक्ते, परन्तु इदानीं शब्दरत्नकारस्य पङ्क्तिं पश्यामश्चेत् समीचीनमेव इति आगतम्। अस्तु, मूलकारस्य अयुक्ततां प्रतिपादयितुम् एवं कश्चित् चिन्तयेत्, तादृशं चिन्तनम् अयुक्तम्, अपास्तम्। परन्तु इदानीं शब्दरत्नकारस्य अत एव इति कथनेन किं भवति? हल्ङ्यापः सूतिसि हल् इति सूत्रन्यासः भवति। अत एव इति एवम् अर्थः वक्तव्यः खलु। अत एव इत्यस्य सङ्गतिः केन भवति? पूर्ववाक्येन सह भवति। मूलकारस्य संरक्षणं यथा शब्दरत्नकारे क्रियते तथैव भैरवीकारेण कृतम् इति। सूत्रम् अस्तु इति आशयात्। कीदृशं सूत्रस्वरूपं कथं जातं? हल्ङ्यापः सूतिसि हल् इति। अपृक्तं दीर्घादित्यो नास्ति इति अस्ति। अस्तु, अत एव इदानीम् आरब्धम्। अत एव आरब्धम् इत्युक्ते एवं सूत्रम् अस्ति इत्यतः अविभाराज्यम् इत्यादौ ढलोपेतनेन दीर्घसिद्धिः। यदि न स्यात् एतादृशं सूत्रस्वरूपं चेत् संयोगान्तलोपः कर्तव्यः। संयोगान्तलोपः कर्तव्यश्चेत् तद् हल्ग्रहणस्य वा प्रयोजनं भवतु, तिसि ग्रहणस्य वा प्रयोजनं भवतु, उभयथापि। एवं च संयोगान्तलोपः प्रवर्तनीयः। यदा संयोगान्तलोपः प्रवर्तते तदानीं रोरी दृष्ट्या संयोगान्तलोपः असिद्धो भवति, रुलोपः रेफलोपः न स्यात्, तदानीं ढलोपे इत्यनेन आकारोपि न स्यात्। अतः यदि एवं सूत्रन्यासः भवति, कथं यथा हल्ङ्यापः सूतिसि हल् इति, तदानीम् अनेन सूत्रेण एव लोपो भवति इत्यतः असिद्धस्य अवसरः एव नास्ति। हल्ङ्यापे सूत्रेण यदा तकारस्य लोपः तदानीम् असिद्धस्य अवसरः एव नास्ति। यदि नास्ति चेत् अभिभाराज्यमिति साधयितुं शक्यते इति एवं पङ्क्तिसमन्वयः स्यात्। परन्तु इदानीम् अस्य असिद्धत्वं कथं वक्तव्यं? संयोगान्तस्य लोप इत्यस्य असिद्धत्वं कथं वक्तव्यम्? तस्य असिद्धत्वे उक्ते इयं पङ्क्ति पूर्वपङ्क्त्या समन्वयितुं शक्यते। पुनः एकवारं पश्यन्तु सूत्रसङ्ख्यां मम तत्र एवं वा? तथैव वा? 8 to 23 8 to 23
अनन्तरं 8348 कदाचित् एतत् कदाचित् सिस्टम् जनरेटेड् पुस्तकं पश्यन्तु दृष्टं पुस्तकमपि अस्ति न न न अस्तु किञ्चित् विचिन्त्य वदामः अत एव इत्यस्य कः आशयः इति अहं किञ्चित् चिन्तयामि पङ्क्तिसमन्वयः कथं स्यात् अस्तु भैरवीकृता पङ्क्तिसमन्वयः कारितः तादृशं कश्चित् चिन्तयेत् तादृशं कश्चित् चिन्तयेत् तच्चिन्तनमपास्तम् इति कथञ्चित् परन्तु अस्य अत एव इत्यस्य साङ्गत्यं कथमिति अस्तु चिन्तयामः ब्रेक् अपेक्षते पञ्चनिमेषाः पुनः आगच्छामः एतत् सूत्रं समापयामः किञ्चिदेव अस्ति समापयिष्यते बहु दिनत्रयात् एतदेव सूत्रं प्रवर्तते यत् कोऽपि पठति यत् पठति दीर्घाच्चेति हलन्तादित्यपेक्षश्चकार इति तद् व्याख्यातारः मूलं पठतु हलन्तादिति अग्रे शब्दरत्नम् किम् एवं मण्डूकप्लुत्या आगच्छति वा मण्डूकप्लुत्या आगच्छति यत्तु गङ्गाप्रवाहेण भवति अस्तु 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 पठतु यत्तु यथा सूत्रं प्राचा व्याख्यातं यन्तात् आवन्तात् दीर्घाच्चेति तन्न ज्ञापो हि दीर्घो न तु तदन्तम् अपि अस्तु इदानीं प्राचीनैः कथं व्याख्यातं नाम यन्तात् आवन्तात् दीर्घाच्च इति यन्तात् ङी शब्दस्य यन्तम् आप् शब्दस्य आवन्तम् इति अर्थं प्रकल्प्य यन्तात् आवन्ताच्च दीर्घात् इति एवम् अर्थः प्रकल्पितः प्राचीनैः एवं व्याख्यातं तन्न तथा व्याख्यानं न सम्भवति कथं यतोहि दीर्घः न यन्तस्य भवति दीर्घः कः भवति ङी एव भवति यन्तं नाम अज्हल् समन्वितं तद् यन्तं नाम तत्र केवलम् अच् न तिष्ठति यन्तं नाम किं भवति तत्र अच्हल् समन्वितम् एव भवति अतः दीर्घ इत्यनेन समन्वयितुं न शक्यते अतः यन्तम् आवन्तं यन्तात् आवन्तात् दीर्घात् इति प्राचीनैः यद् व्याख्यातं तन्न युज्यते यतोहि दीर्घ इति विशेषणं समुदायस्य तु न भवति कस्य भवति ङी आप् इत्यनेव एव अतः यन्तात् आवन्तात् दीर्घात् इति प्राचीनानां व्याख्यानं न युक्तम् इति तन्न ज्ञापो हि दीर्घो न तदन्तमपि ज्ञाप् एव ङी आप् च दीर्घो न तु तदन्तमपि दीर्घम् अतः यन्तात् आवन्तात् दीर्घात् इति वक्तुं न शक्यते न च दीर्घात् यन्तात् इत्यादेः दीर्घः यः ङी तदन्तात् इत्यादेः अर्थः लभ्यते दीर्घादिति पञ्चम्या अनन्वयात् अस्तु तर्हि एवम् अर्थं कल्पयामः दीर्घः यः दीर्घौ यौ ज्ञापौ तदन्तात् यन्तात् आवन्तात् इत्यनयोः दीर्घादित्यनेन अन्वयः न सम्भवति इति उक्तं तस्मात् दीर्घान्तात् यन्तात् आवन्तात् इति पदात् यन्तात् वा आवन्तात् इति पदात् ङी इति स्वीकुर्मः दीर्घ इति शब्देन सह तस्य अन्वयं कुर्मः अतः अर्थः कथं भवति न च दीर्घात् यन्तात् इत्यादेः
दीर्घो योङि तदन्तात् इति एवम् अर्थं कल्पयामः। अर्थात् दीर्घ ञन्तात् आवन्तात् इत्यतः ङि आप् इति पृथक् कृत्वा दीर्घशब्देन सह अन्वयं कुर्मः। एवं च दीर्घः यः ङि तदन्तात् दीर्घः यः आप् तदन्तात् इति एवम् अर्थं यतोहि दीर्घान्तात् आवन्तात् न सम्भवति इति उक्तं। यतोहि समुदायस्य दीर्घत्वं न सम्भवति इति कृत्वा दीर्घान्तात् आवन्तात् इति शब्दात् यत् ङि आप् इति पदम् अस्ति तत् पृथक्कृत्य दीर्घः यः ङि आप् तदन्तात् इति अर्थं कल्पयामः। एवं भवति खलु इति चेत् दीर्घातिथि पंचम्या अनन्वयात् पंचम्या यतोहि दीर्घा ञन्तात् आवन्तात् इति शब्देन अन्वयः सम्भवति पंचम्या दीर्घादिति पंचम्याः इति कृत्वा ततः एकदेशेन अन्वयं कुर्मः वा इति चेत् समासे उपसर्जनयोः ज्ञापोः विशेषणायोगात् विशेषण अयोगात् विशेषण अयोगात्। यतोहि ञन्तं नाम ङि अन्ते यस्य आप् अन्ते यस्य समासः अस्ति तत्र समासे एकदेशः ङि भवति समासे एकदेशः आप् भवति। एकदेशेन अन्वयः दीर्घस्य कर्तुं न समासे विद्यमानस्य एकदेशस्य दीर्घशब्देन सह अन्वयं कर्तुं न शक्यते। यतोहि तत्र ङि आप् किमस्ति उपसर्जनीभूत अस्ति मुख्यं किमस्ति ञन्तम् इति खलु। तर्हि उपसर्जनीभूतस्य ङि इत्यस्य उपसर्जनीभूतस्य आप् इत्यस्य दीर्घ इत्यनेन अन्वयं कर्तुं न शक्यते। समासे विद्यमानस्य एकदेशस्य एकवयवस्य अन्वयं कर्तुं न शक्यते वदति कारणं वदति। उक्तं हि भाष्ये सविशेषणानां वृत्तिर्न वृत्तस्य वा विशेषणयोगो न इति एतेन अनधिसंज्ञं वाक्यम् एतत् प्रसिद्धं वाक्यं सविशेषणानां समास शक्ति पठन वेलायाम् इदं वाक्यं वारं वारं कर्णपथम् आयाति। सविशेषणानां वृत्तिर्न वृत्तस्य च विशेषणयोः। अतः रुद्धस्य इति राज्ञः राजपुरुषः इत्यत्र रुद्धस्य इति विशेषणं राजपदेन सह समासः न भवति। किमर्थम् एकदेशेन समासः न भवति। सविशेषणानां वृत्तिर्न वृत्तस्य वा विशेषणयोगो न। यद् वृत्तं तस्य विशेषणेन सह सम्बन्धोऽपि एकं तु विशेषणस्य वृत्तिः न भवति। यद् वृत्तं तस्य विशेषणेन सह सम्बन्धोऽपि न भवति। इदानीं ङि आप् इति एकदेश एव खलु तस्य सम्बन्धः दीर्घ इति एकदेशस्य सम्बन्धः दीर्घादित्यनेन कर्तुं न शक्यते। उक्तं हि भाष्ये सविशेषणानां वृत्तस्य वा विशेषणयोः एतेन अनधिसंज्ञं ह्रस्वम् इ उ वर्णान्तमित्यपि प्राच वृत्तिः प्रत्युक्ता। एवं च प्राचीनैः अन्यत्रापि एवं व्याख्यानं क्रियते। कथं व्याख्यानं तदन्तं एकदेशे एव विशेषणस्य योगः क्रियते तदपि न सम्भवति। यथा अनधिसंज्ञं ह्रस्वम् इ उ वर्णान्तं इवर्णान्तम् उवर्णान्तं ह्रस्वं भवितुं नार्हति। ह्रस्वः कः भवति इ वा उ वा। तर्हि इवर्णान्त उवर्णान्त मध्ये केवलम् इकारेण सह ह्रस्वस्य अन्वयं कर्तुं न शक्यते। क्वचित् प्राचीनैः तत् अपि कृतं तदपि इदानीं तदपि न युज्यते। यतोहि वृत्तं तस्य विशेषणयोगो न भवति। अनेन प्राचीनानाम् इदं व्याख्यानं ङन्तात् आवन्तात् दीर्घात् यद् व्याख्यानं तदिदानीं न युज्यते इति आगतम्। शब्दरत्नं पठन्तु। कः पठति? दीर्घा चेति हलन्तार इति एतद् अपेक्षश्चकार इति तद् व्याख्यातार। एवं कथं व्याख्यान्ते? प्राचीनाः ङन्तात् आवन्तात् दीर्घात् इति कथं व्याख्यान्ति इत्युक्ते दीर्घाच्च इति उक्तं खलु। तत्र चकारेण हलन्तात्
इत्येतत् अपेक्ष चकारः इति तद्व्याख्यातारः। अर्थात् कथम् उच्यते दीर्घाच्च इति कुत्र अस्ति? तत्र लिङ्गं कुत्र? ञन्तात् आवन्तात् दीर्घाच्च इति। दीर्घाच्च नाम तस्य सम्पूर्णं वदति अयं हलन्तात्, सर्वेषामपि अन्तग्रहणेन वदति। हलन्तात् इत्येतत् अपेक्षा चकार इति चकारेण न केवलं यन्तम् आवन्तम् इति अपितु हलन्तम् इत्यस्यापि ग्रहणम् अस्ति इति तद्व्याख्याता। च ग्रहणेन हलन्तस्यापि अत्र आकर्षः। अस्तु, अतः हलन्तात् यन्तात् आवन्ताच्च दीर्घात् इति प्राचीनानां व्याख्यानं न युक्तम् इति अवगन्तव्यम्। अस्तु, पदत्रयमस्ति खलु तत्र। किं किं? हल् पदमस्ति, नी पदमस्ति, आप् इति पदम्। मूले मनोरमाकारेण किम् उक्तं? प्राचीनैः किं व्याख्यातं? यन्तात् आवन्ताच्च दीर्घाच्च इति। तत्र दीर्घाच्च इत्यत्र च ग्रहणेन किम् उच्यते? न केवलं यन्तादावन्तात् अपितु हल् अपि पदमस्ति खलु सूत्रे, तस्यापि हलन्तात् इत्यरूपेण व्याख्यानं प्राचीनाः कुर्वन्ति, तन्न युक्तम्। तदेव तादृशं व्याख्यानम् इदानीम् अन्तग्रहणपुरस्सरं व्याख्यानं न सम्भवति। दीर्घाच्यते हलन्ताद् इत्येतत् अपेक्ष चकार इति तद्व्याख्यातारः। पुनः अग्रे शब्दरत्नम्। नेतु तदन्तम् अपि इति तस्य अजल समुदाय रूपत्वात् इति भावः। न तु तदन्तमपि मूले कुत्र अस्ति? तन्न ज्ञापो हि दीर्घो न तदन्तमपि। तन्न ज्ञापो हि दीर्घो न तदन्तमपि। अर्थात् दीर्घौ कौ भवतः? ज्ञापो एव भवतः। तदन्तं तु दीर्घः भवितुं नार्हति। अतः तदेव लिङ्गमाश्रित्य वदति न तु तदन्तमपि। किमर्थं न भवति चेत् तस्य अझल् समुदाय रूपत्वात् इति। यतोहि ज्ञन्तम् आवन्तं यद् भवति सः समुदाय अझल् रूपः, तस्य दीर्घत्वं न सम्भवति। दीर्घत्वं कुत्र सम्भवः? नी आपि च सम्भवः। ङौ आपि च सम्भवः। ञन्ते आवन्ते च दीर्घत्वं न सम्भवति। इति भावः। उ वर्णान्तस्य ह्रस्वत्व असम्भवादि प्रत्युक्ता इति अन्तिमं वाक्यमस्ति खलु। एतेन अनतिसंज्ञं ह्रस्वम् इ उ वर्णान्तमित्यपि प्राचो वृत्तिः प्रत्युक्ता इति उक्तं। तदेव वदति इ उ वर्णान्तस्य ह्रस्वत्व असम्भवात् इ उ वर्णयोः एकदेशत्वेन तद्विशेषण असम्भवत् चेत् वः। यतोहि इ वर्णान्तम् उवर्णान्तं ह्रस्वः भवितुं नार्हति। इवर्णान्तम् उवर्णान्तं ह्रस्वः भवितुं। ह्रस्वः कः भवति? इ वा उ वा। इ वर्णान्तम् उवर्णान्तं ह्रस्वः भवितुं नार्हति। एवं च अन्यत्रापि प्राचीनैः इवर्णान्तम् उवर्णान्तमिति अर्थं प्रकल्प्य तत्र एकदेशस्य इकारस्य ह्रस्वेन सह समन्वयं कुर्वन्ति। तादृशं व्याख्यानमपि इदानीम् अपास्तं। यतोहि एकदेशस्य विशेषणेन योगो न भवति। यतोहि भाष्यकृता उक्तं किमुक्तम्? अतः रुद्धस्य राजपुरुष इत्यादिषु समासो रुद्धस्य इति समासः न भवति। इ उ वर्णान्तस्य ह्रस्वत्व असम्भवात् इ उ वर्णयोः एकदेशत्वेन तद्विशेषण असम्भवात् चेति भावः। एतावता इदं सूत्रम् अत्रैव समाप्तिं गच्छति। तर्हि एतावता किम् आगतं? सूत्रस्वरूपं कुत्र स्थितम्? हल् ज्ञापः सूतीसि। तर्हि किं किं प्रत्याख्यातम्? अपृक्तं दीर्घग्रहणं च प्रत्याख्यातम्। अपृक्तग्रहणं तु भाष्यकृता कर्तव्यमिति उक्तं, परन्तु एतैः अपृक्तग्रहणस्य प्रयोजनं नास्ति इति प्रदर्शितं खलु। दीर्घग्रहणविषये भाष्यकारेणापि न उक्तं तत्र, परन्तु अपृक्तग्रहणविषये उक्तं।
तस्य अन्यथा तम अन्यथा प्रतिपाद्य तद्ग्रहणं नापेक्षते इत्युक्तम्। अतः हल्ङ्यापः सूतीसि हल् इत्येव सूत्रस्वरूपं भवतु इति एतावता इदं सूत्रं समाप्तम्। अस्तु, इतोपि पठामः किञ्चित्, विरामः, पुनः आगच्छामः। अधिकं न अर्धघण्टां यावत् पुनः किञ्चित् चर्चयामः। इदानीं बहु तत् कष्टं बहु जालमासीत्, इत्युक्ते ट्राप् इति वदन्ति खलु, तद् बहु इतः ततः करोति। इदानीं लघु लघु सूत्राणि झटिति झटिति समाप्यते। अस्तु, तर्हि 450 आगच्छामः, 5:30 यावत् पठामः।